ं श्रीदेवी खड्गमालास्तोत्रं ह्रीङ्कारासनगर्भितानलसिकां सौः क्लीं कलां बिभ्रतीं सौवर्णाम्बरदारिणीं वरसुधादौतां त्रिनेत्रोज्ज्वलाम् वन्दे पुस्तकपाशमङ्कुशदरां स्रग्भूषितामुज्ज्वलां त्वां गौरीत्रिपुरां परात्परकलां श्रीचक्रसञ्चरिणी ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमः त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी सिकादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्ने बेरुण्डे वह्निवासिनी महावज्रेश्वरी शिवदूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी चित्रे महानीच्ये परमेश्वर परमेश्वरी मित्रे शमयी षष्ठीशमयी बुड्डीशमयी चर्यानादमयी लोपामुद्रामयि अगस्त्यमयि कालतापनमयि धर्माचार्यमयि मुक्तकेशीश्वरमयि दीपकलानादमयि विष्णुदेवमयि प्रभाकरदेवमयि तेजोदेवमयि मनोजदेवमयि कल्याणदेवमयि वासुदेवमयि तेजोदेवमयि मनोजदेवमयि कल्याणदेवमयि वासुदेवमयि रत्नदेवमयि श्रीरामानन्दमयि अनिमासिद्धे लघिमासिद्धे गरिमासिद्धे महिमासिद्धे ईसित्वसिद्धे वसित्वसिद्धे प्राकम्यसिद्धे भुक्तिसिद्धे इच्छासिद्धे सर्वकामसिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षोभिनी सर्वविद्राविनी सर्वाकर्षिणी सर्ववशङ्करी सर्वोन्मादिनी सर्वमहाङ्कुशे सर्वकेचरी सर्वबीजे सर्वयोने सर्वत्रिकण्डे त्रैलोक्यमोहनचक्रस्वामिनि त्रकटयोगिनि कामाकर्षिणि बुद्ध्याकर्षिणि अहङ्काराकर्षिणि शब्दाकर्षिणि स्पर्शाकर्षिणि रूपकर्षिणी रसाकर्षिणी गंधाकर्षिणी चिताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी शरीरकर्षिणी सर्वाशा परिपूरक्रस्वानी गुप्तयोगिनी अनङ्गकुसुमे अनङ्गमेकले अनङ्गमदने अनङ्गमदनातुरे अनङ्गरेखे अनङ्गवेगिनी अनङ्गाङ्कुशे अनङ्गमालिनी सर्वसंक्षोभनचक्रस्वामिनि गुप्ततरयोगिनी सर्वसंक्षोभिनि सर्वविद्राविनी सर्वाकर्षिणि सर्वाह्लादिनि सर्वसम्मोहिनी सर्वस्तम्भिनी सर्वजृम्भिनी सर्ववशङ्करी सर्वरञ्जनी सर्वोन्मादिनी सर्वार्दशादिके सर्वसम्पत्तिपूरणी सर्वमन्त्रमयी सर्वद्वन्द्वक्षयङ्करी सर्वसौभाग्यदायकचक्रस्वामिनी सम्प्रदाययोगिनि सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करी सर्वमङ्गलकारिणी सर्वकामप्रदे सर्वदुःखविमोचनि सर्वमृत्युप्रशमनि सर्वविघ्ननिवारिणि सर्वाङ्गसुन्दरी सर्वसौभाग्यदायिनि सर्वार्धसाधकचक्रस्वामिनि कुलोत्तीर्णयोगिनि सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनि सर्वज्ञानमयी सर्वव्याधिविनाशिनि सर्वाधारस्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षास्वरूपिणि सर्वेप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनि निगर्भयोगिनि वसिनि कामेश्वरी मोदिनी विमले अरुणि जयिनी सर्वेश्वरी कौलिनी सर्वरोगहरचक्रस्वामिनी रहस्ययोगिनी बाणिनी चापिनी पासिनी अङ्कुसिनी महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी महाश्रीसुन्दरी सर्वसिद्धिप्रदचक्रस्वामिनी श्री श्रीमहाभट्टारिके सर्वानन्दमयचक्रस्वामिनि परपररहस्ययोगिनी त्रिपुरे त्रिपुरेश्री त्रिपुरसुन्दरी त्रिपुरवासिनी त्रिपुराश्री त्रिपुरमालिनी त्रिपुरासिद्धे महात्रिपुरसुन्दरी त्रिपुरान्तके महामहेश्वरी त्रि महामहाराज्ञी महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानन्दे महामहास्कन्दे महामहाशये महामहाश्रीचक्रनगरसाम्राज्ञी नमस्ते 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 नमः फलश्रुति एषा विद्यमहासिद्धिदायिनी स्मृतिमात्रत अग्निवातमहाक्षोभे राजाराष्ट्रस्य विप्लवे लुंटने तस्करभये सङ्ग्रामे सलिलप्लवे समुद्रयानविक्षोभे भूतप्रेतादिके भये अपस्मारज्वरव्याधिमृत्युक्षामादिजे भये शकिनी पूतना यक्ष रक्ष कूष्माण्डजे भये मित्रभेदे ग्रहभये यतनेष्वाभिचारिके अन्येष्वपि च दोषेषु मालामन्त्रं स्मरे नर तादृशं खड्गमाप्नोति येन हस्तस्थितेन वै अष्टादशमहाद्वीपसम्राट् भोक्ता भविष्यति सर्वोपद्रविनिर्मुक्तः साक्षात् शिवमयो भवेत् आपत्काले नित्यपूजा विस्तारात् कर्तुमारभेत् एकवारं जपज्ञानं सर्वपूजाफलं लभेत् नवावरणदेवीनां ललिताया महौजस एकत्र गणनारूपो वेदवेदाङ्गगोचर सर्वाङ्गमरहस्यादौ स्मरणात् पापनाशिनी ललिताया महेशान्या मूलाविद्या माहीयसी नरवस्यं नरेन्द्राणां वश्यं नारीवशङ्करम् अनिमादिगुणैश्वर्यं रञ्जनं पापभञ्जनं तत्तदावरणस्तायि देवतावृन्दमन्त्रकं मूलामन्त्रं परङ्गुह्यं परन्दामप्रकीर्तितम् पञ्चदा पञ्चदास्यािवमाला च तादृशी तस्माद् गोप्यतारा गोप्यम् रहस्यं भुक्तिमुक्तिरम्